श्रीगुरुभ्यो नमः हरिः ॐ अथ श्रीमहालक्ष्मी अष्टोत्तरशतनामावलिः हरिः ॐ सर्वोत्तमसर्वोत्तमप्रियायै नमः ॐ भगवत्प्रतिष्ठितायै नमः ॐ देशतः कालतः विष्णुना समव्याप्तायै नमः ॐ श्रीमतो नारायणात् अनन्तगुणहीनायै नमः ॐ ॐ दोषवर्जितायै नमः ॐ विष्णुप्रसादेन किञ्चिद्विष्णुज्ञायै नमः ॐ ब्रह्मवायुभ्यां कोटिगुणाधिकायै नमः ॐ वेदोक्तदनुक्तगुणगणमण्डितायै नमः ॐ एकान्तभक्तोत्तमायै नमः ॐ विच केशवेन बहुमतायै नमः ॐ जगद्धारिकायै जीवभूतायै नमः ॐ परायै नमः ॐ सर्वदा सुखरूपायै नमः ॐ सर्वत्र गाय नमः ॐ अतीन्द्रियायै नमः ॐ असम्भवत्यै नमः ॐ अग्राह्यायै नमः ॐ असत्यायै नमः ॐ हिंसायै नमः ॐ तलामायै नमः ॐ अवैरायै नमः ॐ अक्षरायै नमः ॐ अमरायै नमः ॐ अमूर्तायै नमः ॐ सर्वस्यै नमः ॐ सर्वकर्त्रै नमः ॐ जन्मरहितायै नमः ॐ अलक्षणायै नमः ॐ लोकयोनये नमः ॐ विश्वदायै नमः ॐ मुक्तिदायै नमः ॐ ईशानायै नमः ॐ विष्णुपत्न्यै नमः ॐ लक्ष्मी नमः ॐ औपलायै नमः ॐ प्रियै नमः ॐ सुविद्यायै नमः ॐ महापुरुषायै नमः ॐ महत्ब्रह्मणे नमः ॐ परजीवाय नमः ॐ परचितये नमः ॐ श्रियै नमः ॐ भुवे नमः ॐ दुर्गायै नमः ॐ अम्भृण्यै नमः ॐ महालक्ष्म्यै नमः ॐ दक्षिणायै नमः ॐ सीतायै नमः ॐ जयन्त्यै नमः ॐ त्यायै नमः ॐ रुक्पि्यै नमः ॐ पद्मायै नमः ॐ अम्बिकायै नमः ॐ कूटस्थितायै नमः ॐ अव्यक्ताय नमः ॐ अक्षराय नमः ॐ त्रिविधनाशशरीरहितायै नमः ॐ प्रलये प्रिलयायै नमः ॐ अनिर्देशा अनि अनिर्देश्यायै नमः ॐ अचिन्त्यायै नमः ॐ अचलायै नमः ॐ ध्रुवाय नमः ॐ नारायणगुणाश्रयायै नमः ॐ अजरायै नमः ॐ द्वितीयप्रवृत्तिविशेषायै नमः ॐ लएपिशुताय नम वो हाँ। अज्ञाताय नम वो हाँ। ओं लोकोन नए नम वो हाँ। विश्वय नम वो हाँ। रजस्काय नम वो हाँ। मोहिकाय नम वो हाँ। अज्ञानद नम वो हाँ। नमः नम हाँ। भागवतत्वेनैव <Sess> पूज्यायै नमः ओं परमपरार्धरसतमायै नमः ॐ पतित्वेन गुरुत्वेन च हर्युपासकायै नमः ॐ ब्रह्माद्यपेक्षया ध्यायसे नमः ॐ शिववायुभ्यां प्रविष्टायै नमः ॐ पुरुप्राणायै नमः ॐ अधिदेवायै नमः ॐ नित्ययौवनवत्यै नमः ॐ ज्ञानमयायै नमः ॐ सर्वदेवका पूज्यायै नमः ॐ चतुष्कपर्दायै नमः ॐ युवत्यै नमः ॐ स्वपेशायै नमः ॐ धृतप्रतीकायै नमः ॐ ज्ञानालङ्कृतायै नमः ॐ सुपर्णवृषणसङ्गतायै नमः ॐ रुद्रादिभिः परिवारभूतैः परिवृतायै नमः ॐ वो नमः ॐ याजकेभ्यः सम्पदां नमः ॐ प्राज्ञै नमः ॐ यज्ञियानां वसूनां सङ्गमयित्रै नमः प्रथमायै चिकितुष्यै नमः ॐ पुरुस्तानेषु देवैः पूजार्थं प्रतिष्ठापितायै नमः ॐ भूरिस्तात्रायै नमः ॐ भूरिस्थानेषु देवानां वेषयन्त्यै नमः ॐ अन्नभोजयित्र्यै नमः ॐ सर्वदर्शयित्र्यै नमः ॐ सर्वप्रचेष्टयित्रै नमः ॐ सर्वश्रावयित्र्यै नमः ॐ रुद्रपददात्रै नमः ॐ ब्रह्मपददात्रै नमः ओं नमः ॐ सुमेधस्त्वप्रदायै नमः ॐ लोकधारिण्यै नमः ॐ परब्रह्मणः परमानुग्रहपात्रभूतायै नमः ॐ श्रीकृष्णार्पणमस्तु